संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हमने किंतु इस अव्यय के बारे में जान लिया। इस पाठ में उसका स्मरण करके आगे बढ़ेंगे। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे भवताम सर्वेषां हार्दं स्वागतम्। पूर्वतन पाठे वयं किंतु इति अव्ययस्य अभ्यासं कृतवन्तः। तस्य पुनस्मरणं कुर्मः। यथा मम समीपे करवस्त्रम् अस्ति किन्तु उपयोगं न करोमि। द्वितीयवाक्यं वदामि। मम समीपे लेखनी अस्ति किन्तु न लिखामि। मम समीपे शतं रूप्यकाणि सन्ति किन्तु व्ययं न करोमि। एवमेव किञ्चित् अभ्यासं कुर्मः। अत्र एकं वाक्यमस्ति। मम समीपे बहु धनम् अस्ति किन्तु एतस्य अग्रे भवन्तः वदन्ति। उदाहरणार्थं मम समीपे बहु धनम् अस्ति किन्तु अहं बहिः न प्रकटयामि। वदन्ति वा? क्रमशः वदन्तु। मम समीपे बहु धनम् अस्ति किन्तु वित्तकोशे न स्थापयामि। मम समीपे बहु धनम् अस्ति किन्तु अपव्ययं न करोमि। मम समीपे बहु धनम् अस्ति किन्तु वाहनं न क्रीणामि। उत्तमम्। मम समीपे बहु धनम् अस्ति किन्तु अहं दुष्टेभ्यः न ददामि। उत्तमम्। मम समीपे बहु धनम् अस्ति किन्तु भोगं न करोमि। मम समीपे बहु धनम् अस्ति किन्तु वितरणं न करोमि। मम समीपे बहु धनम् अस्ति किन्तु मनश्शान्तिः नास्ति। मम समीपे बहु धनम् अस्ति किन्तु न दर्शयामि। मम समीपे बहु धनम् अस्ति किन्तु अन्येभ्यः न ददामि। मम समीपे बहु धनम् अस्ति किन्तु न ददामि। मम समीपे बहु धनम् अस्ति किन्तु अपात्राय दानं न करोमि। अपात्राय दानं न करोमि। मम समीपे बहु धनम् अस्ति किन्तु वित्तकोशे स्थापयितुं न इच्छामि। मम समीपे बहु धनम् अस्ति किन्तु अहं दानं न करोमि। मम समीपे बहु धनम् अस्ति किन्तु अहं सर्वं न ददामि। इदानीं किन्तु इति उपयोगं कृत्वा विविधानि वाक्यानि वदन्ति वा? मम समीपे बहु कङ्कणानि सन्ति अहं न धरामि। किन्तु इति उपयोगं कृत्वा वदतु। मम समीपे बहु कङ्कणानि सन्ति किन्तु अहं न धरामि। मम अत्यन्तं बुभुक्षा अस्ति किन्तु भोजनं न रोचते। यानम् अत्रैव अस्ति किन्तु अहं पादाभ्याम् एव अटामि। पण्डितस्य अधिकज्ञानम् अस्ति किन्तु उपयोगं न करोति। अद्य विद्यालयः अस्ति किन्तु अहं विद्यालयं न गतवान्। परीक्षा सन्निहिता अस्ति किन्तु पठनं न समाप्तम्। कृष्णः सम्यक् पठति किन्तु तस्य अहङ्कारः नास्ति। कः? कृष्णः। अद्य वृष्टिः अस्ति किन्तु बालः छत्रं न नयति। अहं मधुरं बहु इच्छामि किन्तु आरोग्यं सम्यक् नास्ति। अहं मधुरं बहु इच्छामि किन्तु आरोग्यं सम्यक् नास्ति। वदतु। अहं मधुरं बहु इच्छामि किन्तु आरोग्यं सम्यक् नास्ति। मम समीपे बहु साहित्यपुस्तकानि सन्ति किन्तु पठितुं समयः नास्ति। गोपालस्य शिरः अस्ति किन्तु बुद्धिः नास्ति। अहं पायसं खादितुम् इष्टवती किन्तु अम्बा न दत्तवती। देवालयः मम गृहे समीपे अस्ति। देवालयः मम गृहस्य समीपे अस्ति किन्तु अहं प्रतिदिनं न गच्छामि। मम समीपे पुस्तकम् अस्ति किन्तु अहं सर्वं न पठामि। श्रीमन् अन्तः आगच्छामि वा? आगच्छतु आगच्छतु। इदानीं
एकस्य नूतन पाठ्यांशस्य अभ्यासं कुर्मः। एतत् किं फलम्? उत्तमम्। एषा का? सा छुरिका। अहं स्वादुफलस्य उपरि छुरिकां पातयामि। निश्चयेन पातयामि। निश्चयेन पतति वा? निश्चयेन पतति। निश्चयेन पतति। निश्चयेन न पतति? न पतति। निश्चयेन निश्चयेन पातयामि। इदानीं कः स्वादुफलस्य उपरि छुरिकां पातयति? अहं निश्चयेन पातयामि। अहं निश्चयेन पातयामि। अहं निश्चयेन पातयामि। अहं छुरिकां निश्चयेन पातयामि। आगच्छतु। सः प्रायशः न पातयति। अहं निश्चयेन पातयामि। अहम् उक्तवान् किल भवान् निश्चयेन न पातयति इति। गच्छतु। निश्चित रूप से इस अर्थ बताने के लिए निश्चयेना इस शब्द का प्रयोग किया जाता है। जैसे अहम् निश्चयेना मंत्री भविष्यामि। अहम् निश्चयेना सत्कार्यं करोमि। एतादृश वाक्यानि वदन्ति वा? अहम् निश्चयेना अकार्यं न करोमि। अहम् निश्चयेना विज्ञानी भविष्यामि। अहम् निश्चयेना भविष्ये संस्कृतं पाठयामि। उत्तमम्। अहं निश्चयेन देवालयं गच्छामि। अहं निश्चयेन संस्कृताध्ययनं करोमि। संस्कृताध्ययनं करोमि। संस्कृताध्ययनं करोमि। अहं निश्चयेन समाजसेवां करोमि। अहं निश्चयेन पुस्तकं पठामि। अहं निश्चयेन भारत इतिहासं जानामि। उत्तमम्। अहं निश्चयेन संस्कृतकार्यं करोमि। अहं निश्चयेन स्नानं करोमि। अहं निश्चयेन सेवाकार्यं करोमि। अहं निश्चयेन दन्तचोर वीरप्पन् गृह्णामि। अहं निश्चयेन संस्कृतेन सम्भाषणं करोमि। अहं निश्चयेन सेवाकार्यं करोमि। भानुवासरे अहं निश्चयेन चित्रमन्दिरं गच्छामि। अहं निश्चयेन अद्य निद्रां करोमि। अद्य कक्षां प्रति वारुणी विलम्बेन आगतवती। तस्य कारणं वयम् ऊहित्वा वदामः। प्रायशः इति उपयोगं कृत्वा वाक्यं वदामः। वदन्ति वा? सा प्रायशः चलनचित्रं कृतवती आसीत्। प्रायशः सा भूरिभोजनं कृत्वा निद्रां कृतवती। प्रायशः मार्गे वाहनसम्मर्दः आसीत्। प्रायशः सा देवालयं गतवती। प्रायशः सा विस्मृतवती। प्रायशः सा अस्वस्था आसीत्। प्रायशः तस्य वाहनं न लब्धम्। प्रायशः सा क्रीडामग्ना आसीत्। इदानीं वारुणी एव कारणं वदति। वारुणी भगिनी, किमर्थं विलम्बेन आगतवती? अहं ग्रन्थालयं गतवती आसम्, अतः अहं विलम्बेन आगतवती। इदानीं प्रायशः इति उपयुज्य वाक्यानि वदामः। वदन्ति वा? प्रायशः अहम् अद्य आपणं गच्छामि। प्रायशः मम सखी श्वः दूरवाणीं करिष्यति। प्रायशः श्वः एषा चन्द्रलोकं गमिष्यति। प्रायशः अहं श्वः देवालयं गमिष्यामि। प्रायशः सः निद्रां करोति। प्रायशः अहं सैनिका भविष्यामि। प्रायशः आगामिमासे अहं विदेशं गमिष्यामि। उत्तमम्। प्रायशः भारतीयः शान्तिप्रियः। उत्तमम्। प्रायशः सः प्रथमस्थानं प्राप्नोति। उत्तमम्। प्रायशः अद्य वृष्टिः भविष्यति। प्रायशः अहं सायङ्काले चित्रमन्दिरं गच्छामि। जब उत्तर बताने वाले को संदेह रहता है तब वह प्रायशः शब्द का प्रयोग करता है। एतद् विषये पुनः अन्यमेकम् अभ्यासं कुर्मः। अहं कृष्णफलके चित्रलेखनस्य आरम्भं करोमि। एकां रेखां लिखामि अथवा किञ्चित् वर्धयामि, तदा भवन्तः वाक्यानि वदन्ति। अहं किं लिखामि इति। अस्तु वा? तत्र निश्चयेन प्रायशः इति शब्दं भवन्तः योजयन्तु।
निश्चयेन प्रश्नार्थकचिह्नं लिखति प्रायशः भवान् वृक्षस्य चित्रं लिखति प्रायशः भवान् हंसस्य चित्रं लिखति प्रायशः भवान् बालकस्य चित्रं लिखति प्रायशः भवान् सर्पस्य चित्रं लिखति प्रायशः व्याघ्रस्य चित्रं लिखति कः वदति प्रायशः भवान् भवता पत्न्या चित्रं लिखति प्रायशः भवान् पत्रिकायाः चित्रं लिखति अस्तु पुनः किञ्चित् साहाय्यं करोमि निश्चयेन भवान् मीनस्य चित्रं लिखति निश्चयेन भवान् नौकाचित्रं लिखति फलस्य चित्रं वा निश्चयेन भवान् पर्णस्य चित्रं लिखति इदानीम् अन्यमेकम् अभ्यासं कुर्मः भवान् आगच्छतु एषः जीवने अग्रे कः भविष्यति इति ऊहां कुर्वन्तु वाक्यं वदन्तु वाक्ये निश्चयेन अथवा प्रायशः द्वयोर्मध्ये एकं शब्दं योजयित्वा वाक्यं वदन्तु सः निश्चयेन शिक्षकः भविष्यति सः निश्चयेन नटः भविष्यति सः निश्चयेन चोरः भविष्यति सः निश्चयेन सैनिकः भविष्यति सः निश्चयेन वैद्यः भविष्यति सः निश्चयेन विज्ञानी भविष्यति सः प्रायशः विद्वान् भविष्यति सः प्रायशः विमानचालकः भविष्यति सः निश्चयेन वेदपण्डितः भविष्यति सः निश्चयेन विदेशप्रयाणं गमिष्यति करिष्यति करिष्यति पुनः वदतु सः निश्चयेन विदेशप्रयाणं करिष्यति सः निश्चयेन तन्त्रज्ञानी भविष्यति सः प्रायशः भोजनप्रियः भविष्यति सः निश्चयेन मूर्खः भविष्यति एषः प्रायशः विदूषकः भविष्यति भवान् कः भविष्यति अहं निश्चयेन विद्यालयस्य संस्थापकः भविष्यामि उत्तमम् उत्तमम् उपविशतु एतत् पुस्तकं लघुपुस्तकम् एतस्य पुस्तकस्य अपेक्षया एतत् पुस्तकं बृहत् अस्ति एतस्य अपेक्षया एतत् पुस्तकं बृहत् अस्ति एतस्य पुस्तकस्य अपेक्षया एतत् पुस्तकं बृहत् अस्ति एतस्य पुस्तकस्य अपेक्षया एतत् पुस्तकं बृहत् अस्ति काकः काकस्य अपेक्षया शुकः सुन्दरः अस्ति काकस्य अपेक्षया शुकः सुन्दरः अस्ति एतस्याः वेण्याः अपेक्षया एतस्याः वेणी दीर्घा अस्ति एतस्याः वेण्याः अपेक्षया एतस्याः वेणी दीर्घा अस्ति उत्तिष्ठतु उत्तिष्ठतु गिरिजायाः अपेक्षया सावित्री उन्नता अस्ति गिरिजायाः अपेक्षया सावित्री उन्नता अस्ति का उन्नता अस्ति एतस्य दण्डस्य अपेक्षया एषः दण्डः दीर्घः अस्ति एतस्य दण्डस्य अपेक्षया एषः दण्डः दीर्घः अस्ति केरळस्य अपेक्षया कर्णाटकं बृहत् अस्ति पाकिस्तानस्य अपेक्षया भारतदेशः बृहत् अस्ति इदानीम् अपेक्षया इति उपयुज्य वाक्यानि वदन्तु अजस्य अपेक्षया गजः स्थूलः अस्ति उत्तमम् अजयाः अपेक्षया जानवी बुद्धिमती उत्तमम् अन्यभाषा अपेक्षया संस्कृतभाषा सरला अस्ति उत्तमम् बकस्य अपेक्षया हंसः सुन्दरः उत्तमम्
रामायण अपेक्षया महाभारत बृहत् अस्ति उत्तम मम गट्याः अपेक्षया वारुण्यः गटी सुंदरी अस्ति उत्तम मम अपेक्षया अंबिका उन्नता अस्ति दण्डदीपस्य अपेक्षया सूर्यः अधिकः प्रकाशः अस्ति उत्तम अर्जुनस्य अपेक्षया एकलव्य उत्तम दूरतम पुनः वदतु अर्जुनस्य अपेक्षया एकलव्य उत्तम धनुर्धरः उत्तमः धनुर्धरः पूर्णवाक्यं वदतु अर्जुनस्य अपेक्षया एकलव्य उत्तमः धनुर्धरः दुर्योधनस्य अपेक्षया श्रीकृष्णः उत्तमः दुर्जन सहवास अपेक्षया दुर्जन सहवास अपेक्षया सज्जन सहवास उत्तमः एतस्य अपेक्षया एषः बुद्धिमान अस्ति जब दो वस्तुओं का तुलना करते हैं तब इसका प्रयोग होता है अब आप एक दृश्य देखिए जिसका संभाषण में अपेक्षया इस शब्द का बार बार प्रयोग किया गया है बोहो निबंधानां संग्रह अस्ति वा अस्ति तत्र पश्यतु एतस्य अपेक्षया बृहत् पुस्तकं नास्ति वा किमर्थं विश्वविद्यालये निबन्धस्पर्धा अस्ति तदर्थम् अधिकविषयसङ्ग्रहः करणीयः अस्ति तथा वा आगच्छतु ददामि एतत् पुस्तकं पश्यतु तस्य अपेक्षया उत्तमम् अस्ति उत्तमम् मम सख्याः समीपे एतत् पुस्तकं नास्ति तस्य अपेक्षया अहम् अधिकविषयसङ्ग्रहं कर्तुं शक्नोमि यदि सा अन्यत् पुस्तकं प्राप्नोति तर्हि भवत्याः अपेक्षया अधिकं विषयसङ्ग्रहं करोति एवं वा परन्तु अस्माकं ग्रन्थालयस्य अपेक्षया उत्तमः ग्रन्थालयः अन्यः नास्ति अतः सा तत् प्राप्तुं न शक्नोति भवतु अहम् इदानीं गच्छामि श्वः सर्वेषाम् अपेक्षया शीघ्रम् अत्र आगत्य सर्वं पठामि अस्तु तथैव करोतु इदानीं वयम् एकं सुभाषितं शृणुमः जलबिन्दुनिपातेन क्रमशः पूर्यते घटः सहेतु सर्वविद्यानां धर्मस्य च धनस्य च जलबिन्दुनिपातेन क्रमशः पूर्यते घटः सहेतु सर्वविद्यानां श्रुतस्य सुभाषितस्य अर्थः एवमस्ति क्रमशः जलं पतति नलिकातः परन्तु पात्रम् अवश्यं पूर्णं भवति यद्यपि बिन्दुशः पतति अल्पमिति जनः न त्यजति क्रमशः पात्रं पूर्णं भवति एवमेव विद्यायाः सङ्ग्रहः अपि क्षणशः कणशः भवति सः अग्रे पूर्णः भविष्यति एवमेव धर्मकार्याणि अपि सः कुर्वन् गच्छतु जीवने अवश्यं धर्मिष्ठः भवति एवमेव विद्यायाः सम्पादनं धनस्य सम्पादनमपि तथैव कणशः धनसम्पादनं करणीयम् एकनाणकं नाणकद्वयं नाणकत्रयम् इति न त्यक्तव्यं सर्वमपि सङ्गृह्य सङ्गृह्य सः अग्रे प्रभूतं धनं सम्पादयिष्यति एवं सुभाषितकारः वदति विद्यायाः सम्पादनं
धनस्य सम्पादनं धर्मस्य सम्पादनं क्रमशः भवति सः पूर्णः भवति। सुभाषित का अर्थ यह है, जल के एक एक बूंद के गिरने से कुछ समय में घड़ा भर जाता है, वैसे ही बिंदु ग्रहण के माध्यम से धन और धर्म की वृद्धि होती है। इदानीम् अहम् एकां कथां वदामि। कावेरी नद्याः तीरे एकं गुरुकुलं। गुरुकुले वटवः सन्ति, बालकाः। ते प्रतिदिनं नियमितं जीवनं कुर्वन्ति, प्रातःकालतः रात्रिपर्यन्तं नियमितं जीवनं। उत्तिष्ठन्ति, अध्ययनं कुर्वन्ति, योगासनादिकं कुर्वन्ति, एवं पवित्रं जीवनं तेषां। भिक्षाटनं तेषां कार्यं। बहिः गच्छन्ति, भिक्षां याचित्वा गृहम् आनयन्ति, मिलित्वा सर्वे खादन्ति। एवं गुरुकुलस्य नियमः, पद्धतिः। एकदा सुन्दरः नाम बालकः भिक्षाटनार्थं बहिः गच्छति। भिक्षाटनं कृत्वा सर्वं सङ्गृह्य प्रत्यागच्छति। आगमनसमये मार्गे एकं शिलाखण्डं पश्यति। सुन्दरः शिलाखण्डः, नीलवर्णः, कन्दुक आकारेण अस्ति। अतः तस्य कुतूहलं भवति, हस्तेन गृह्णाति, तस्य समीपे स्थापयति, क्रीडार्थं वा उपयोगः भवति इति चिन्तयति। गुरुकुलम् आगच्छति, तस्य मित्राणि सन्ति, मित्रेभ्यः दर्शयति। बालकाः शिलाखण्डं गृहीत्वा क्रीडन्ति, एवं प्रतिदिनं सायङ्काले शिलाखण्डं गृहीत्वा क्रीडन्ति। एकदा गुरुः पश्यति शिलाखण्डं, सः सुन्दरम् आहूय पृच्छति, हे सुन्दर, एतं शिलाखण्डं भवान् प्राप्तवान्, परन्तु एतेन शिलाखण्डेन इतः परं भवान् न क्रीडतु, अन्येन शिलाखण्डेन क्रीडतु। एतं शिलाखण्डं गृहीत्वा भवान् आपणं गच्छतु, एतस्य विक्रयणं करोतु इति वदति। गुरोः आज्ञा, सः सुन्दरः आपणं गच्छति, शाकापणं गच्छति। प्रथमतः शाकापणिकं पृष्टवान्, भवान् एतं शिलाखण्डं क्रीणाति वा? आपणिकः वदति, नाणकद्वयं ददामि। तदा सः बालकः गुरुं पृच्छामि इति प्रत्यागच्छति। गुरुः वदति, भोः, इदानीं पुनः अन्यत्र विचारयतु, विक्रयणात् पूर्वं मां पुनः एकवारं पश्यतु इति वदति। सः तथैव बालकः अन्यत्र गच्छति। सुन्दरः क्रीडनकविक्रेतुः समीपं गच्छति। सः तं विचारयति, एतस्य मूल्यं कियत् ददाति? सः वदति, अहं रूप्यकद्वयं ददामि। तदा बालकः पुनः गुरोः समीपम् आगच्छति। तदा गुरुः पुनः वदति, इदानीं भवान् नगरान्तरं गच्छतु, तत्र विचारयतु। सः बालकः नगरं गच्छति, तत्र आभरणस्य आपणं पश्यति, आभरणविक्रेतारं पृच्छति, एतस्य शिलाखण्डस्य मूल्यं कियत्? अहम् एतं शिलाखण्डं विक्रेतुम् इच्छामि। सः आपणिकः परीक्षां करोति सूक्ष्मतया। सः वदति, भोः बाला, एतस्य शिलाखण्डस्य मूल्यम् अमूल्यमस्ति। यदि अहम् आपणे स्थितस्य सर्वस्य आभरणस्य विक्रयणं करोमि, तथापि एतस्य शिलाखण्डस्य मौल्यं न भवति। तावदस्ति एतस्य शिलाखण्डस्य मौल्यं। यदि भवान् विक्रेतुमिच्छति, मया आपणः त्यक्तव्यः भवति। तदा बालकः अमूल्यं शिलाखण्डं गृहीत्वा पुनः गुरोः समीपं गच्छति। गुरुः वदति, भवता शिलाखण्डस्य मौल्यं ज्ञातव्यं चेत् रत्नपरीक्षकेण भवितव्यं, तदा एव शिलाखण्डस्य वास्तविकमौल्यं किम् इति ज्ञायते इति गुरुः वदति। पुनः वदति, पश्यन्तु, जनानां समीपे अत्यमूल्यं वस्तु अस्ति, जीवनं नामकं, परन्तु ते मौल्यं न जानन्ति। यदि सम्यक् मौल्यं ज्ञात्वा व्यवहरन्ति, तेषां जीवनमपि अत्यमूल्यं भवति।
एवं गुरुः कथा द्वारा संदेशं ददाति। कथायाः अर्थः ज्ञातः किल? धन्यवादः। नमो नमः।